इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां भारत एआई इम्पैक्ट एक्सपो 2026 इत्यस्य उद्घाटनं करिष्यति। भारत एआई इम्पैक्ट शिखर सम्मेलनमद्य नवदिल्ल्याम् आरभते। अनेन शिखर सम्मेलनेन भारतस्य कृत्रिम बुद्धिमत्तायाः जनाधारित प्रयासः द्योतते। कश्मीरे पूर्वोत्तर राज्येषु माओवादिभिः प्रभावितेषु क्षेत्रेषु च हिंस्रघटनाः 80% यावत् न्यूनाः अभवन् इति प्रोक्तवान् केन्द्रीय गृहमन्त्री अमित शाहः। अपि च T20 क्रिकेट विश्वचषके अफगानिस्तान दलं UAE दलं 5 क्रीडकानां हानौ पराजित्य प्रथम विजयम् अध्यगच्छत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां भारत एआई इम्पैक्ट एक्सपो 2026 इत्यस्य उद्घाटनं करिष्यति। 5 दिवसात्मकं प्रदर्शनं इंडिया एआई इम्पैक्ट समिट इत्यनेन सहैव आयोजितं भवति। अस्मिन् कार्यक्रमे ऑस्ट्रेलिया, जापान, रशिया, यूनाइटेड किंगडम, फ्रांस, जर्मनी, इटली, नीदरलैंड्स, स्विट्जरलैंड, सर्बिया, एस्टोनिया, ताजिकिस्तान, अफ्रीका चेत्यादयः 13 देशाः एआई पर्यावरण व्यवस्थायाम् अन्ताराष्ट्रिय सहयोगं प्रदर्शयिष्यन्ति। प्रदर्शने 300तः अधिकानि क्यूरेटेड प्रदर्शन मण्डपानि प्रत्यक्ष प्रदर्शनानि च आयोक्ष्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रोक्तवान् यत् देशवासिनां कृते एषः अतीव गौरवास्पदः विषयः अस्ति यत् इंडिया एआई इम्पैक्ट समिट इत्यस्य कृते समग्र जगतः जनाः भारतं प्रति आगच्छन्ति। सामाजिक सञ्जाल माध्यमेन श्रीमोदीवर्यः शिखर सम्मेलनाय विश्वनेतृभ्यः, उद्योगनेतृभ्यः, नवान्वेषकेभ्यः, नीति निर्मातृभ्यः, शोधकर्तृभ्यः, तन्त्रज्ञान प्रेमिभ्यः च स्वागतपूर्वकं वर्धापनं प्रायच्छत्। अयं देशः विज्ञान तन्त्रज्ञान क्षेत्रे द्रुतगत्या प्रगतिं कुर्वन् अस्ति इति प्रमाणमस्ति। वैश्विक विकासाय महत्वपूर्णं योगदानम् अनेन प्रदत्तम् इत्यपि श्रीमोदी प्रत्यपादयत्। प्रधानमन्त्री उक्तवान् यत् अयम् अवसरः देशस्य युवकानां क्षमताम् अपि दर्शयति। सः इत्यपि अधोरेखितवान् यत् सम्मेलनस्य विषयः सर्वजनहिताय सर्वजनसुखाय अथवा सर्वेभ्यः कल्याणाय सर्वेभ्यः सुखाय इति अस्ति। यः मानवकेन्द्रित प्रगतिं साधयितुं कृत्रिम बुद्धिम् उपयोक्तुं देशस्य सहभागितां प्रतिबद्धतां च प्रतिबिम्बयति। भारत एआई इम्पैक्ट शिखर सम्मेलनमद्य नवदिल्ल्याम् आरभते। 5 दिवसीयम् एतत् शिखर सम्मेलनं ग्लोबल साउथ इत्यत्र आयोजितं प्रथमं वैश्विक एआई शिखर सम्मेलनं वर्तते। एतत् शिखर सम्मेलनं वैश्विक एआई कार्यसूचीं निर्माय प्रमुख मञ्चरूपेण भारतस्य भूमिकां सुदृढं करिष्यति। शिखर सम्मेलने 100 देशाः आमन्त्रिताः। 2 लक्षतः अधिकाः जनाः च अन्तर्जालमाध्यमेन पञ्जीकरणं कृतवन्तः। 20 देशानां विश्वनेतारः अस्मिन् कार्यक्रमे भागं ग्रहीष्यन्ति। तेषु फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रों, ब्राजील देशस्य राष्ट्रपति लुइस इनासियो लुला डा सिल्वा, स्पेन देशस्य राष्ट्रपतिः पेड्रो सांचेज परेज कास्टेजोन, स्विट्जरलैंड देशस्य राष्ट्रपति गाय पार्मेलिन, नीदरलैंड्स देशस्य प्रधानमन्त्री डिक शूफ, UAE देशस्य अबुधाबी नगरस्य युवराजः शेख खालिद बिन मोहम्मद बिन जायद अल नह्यान, मॉरिशस देशस्य प्रधानमन्त्री डॉ नवीन चंद्रा रामगुलाम, श्रीलंका राष्ट्रपति अनुराग कुमार दिसानायका, सेशेल्स देशस्य उपराष्ट्रपति सेबेस्टियन पिल्लई, भूटान देशस्य प्रधानमन्त्री शेरिंग तोब्गे च सन्ति। विदेश मन्त्रालयः अवदत् यत् बोलिविया, क्रोएशिया, एस्टोनिया, फिनलैंड, ग्रीस, गयाना, कजाकस्तान, लिechtenstein, सर्बिया, स्लोवाकिया चेत्यादीनां देशानां नेतारः अपि अस्मिन् सम्मेलने भागं ग्रहीष्यन्ति। अस्मिन् शिखर सम्मेलने 45तः अधिकानां देशानां मन्त्री प्रतिनिधि मण्डलानि अपि भागं ग्रहीष्यन्ति। आज भारत एआई इम्पैक्ट समिट के पहले दिन भारत मंडपम और सुषमा स्वराज भवन में विभिन्न विषयों पर पैनल चर्चाएं आयोजित की जा रही हैं। इनमें एआई के युग में रोजगार का भविष्य, भारत की न्यायिक प्रणाली को परिवर्तित करने में एआई की भूमिका,
सड़क सुरक्षा के लिए एआई और सशक्त कृषि के लिए एआई जैसे विषय शामिल हैं। एआई के रणनीतिक महत्व को स्वीकार करते हुए भारत ने एक सुदृढ़ और समावेशी एआई पारिस्थितिकी तंत्र के निर्माण को उच्च प्राथमिकता दी है। इंडिया एआई मिशन, एआई कंप्यूट अवसंरचना का विकास, स्वदेशी एआई मॉडलों को प्रोत्साहन तथा बड़े पैमाने पर क्षमता निर्माण कार्यक्रमों जैसी पहले देश में जिम्मेदार और विश्वसनीय एआई अपनाने के लिए मजबूत आधार तैयार कर रही है। अंकित कुमार के साथ अमन यादव, आकाशवाणी समाचार, दिल्ली। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। मुख्य आर्थिक परामर्शदः वी अनंत नागेश्वरन् वर्यः अद्य उक्तवान् यत् शिक्षा परिष्कार माध्यमेन सामूहिक आजीविकायाः क्षमतया सह एआई इत्यस्य स्वीकरणम् अपि संयुज्य भारतं वैश्विकरूपेण नेतृत्वं कर्तुं शक्नोति। श्री नागेश्वरन् वर्यः नवदिल्ल्याम् ऑल इम्पैक्ट समिट 2026 इति शिखर सम्मेलने फ्यूचर ऑफ एम्प्लॉयबिलिटी एआई इति प्रसंगद्वयम् अधिकृत्य आयोजिते सत्रे एतानि वक्तव्यानि प्रायच्छत्। सः अवदत् यत् भारतं विशालतमेषु सामाजिकतन्त्रेषु अन्यतमं भवितुम् अर्हति, यत्र संघर्षस्य अपेक्षया मशीन लर्निंग मानव संसाधनानि च परस्परं पूरकानि भवितुं शक्नुवन्ति। For India, this is not a debate about the future of work. It is a decision about the future of growth, social stability and cohesion. We must act and act now. The first step begins with a reform of our education and pedagogy and the teaching and the imparting of foundational skills. एजवर्व इत्यस्य प्रमुखः सतीशः सीतारमैया अवदत् यत् एआई इति द्रुतर क्षमता गुणक रूपेण कार्यं करिष्यति। सहैव एआई तरंगोपरि जीवनपर्यन्तं शिक्षणक्षमता एव मूलमन्त्रं भविष्यति। सः पुनः अवदत् यत् एआई इत्यनेन व्यापारेषु अधिकोत्पादक क्षमता प्राप्स्यते। सः इत्यपि अवदत् यत् एआई इत्यस्य माध्यमेन कार्यनिष्पादनस्य उत्तरदायित्वं स्वीकर्तुम् अन्ततः एकः मनुष्यः भवेत्। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः इंडिया एआई इम्पैक्ट समिट इत्यस्य वर्णनं भारतस्य तादृश प्रयासरूपेण अकरोत् यादृशे भारतीयः प्रथमः लोकतान्त्रिक व्यवहारेण सह एआई इत्यस्य च भविष्यनिर्माणस्य प्रयासः कृतः अस्ति। सामाजिक सञ्जाल माध्यमेन श्रीराधाकृष्णन् वर्यः अवदत् यत् अस्मिन् शिखर सम्मेलने सर्वजनहिताय सर्वजनसुखाय इति विषयः प्रतिबिम्बितः अस्ति। भारतीय सेना सैन्य क्षेत्रस्य विस्तरेण सह सुस्थिरतायाः सुदृढीकरणार्थं परिचालन सज्जतां वर्धितुं भविष्यस्य सज्जतां रक्षा क्षमतानां निर्माणाय च एआई इत्यस्य एकीकरणस्य महत्त्वम् अस्मिन् एआई इम्पैक्ट इति शिखर सम्मेलने प्रकाशयिष्यति। सामाजिक सञ्जाल माध्यमेन सेना अवदत् यत् आगन्तुकाः नवदिल्ल्याः भारतमण्डपे भारतीय सेनायाः एआई प्रदर्शनी इत्यत्र आधुनिकानि द्वयोपयोगि तन्त्रज्ञानानि च अन्वेष्टुं शक्नुवन्ति। केन्द्रीय गृहमन्त्री अमित शाहः प्रोक्तवान् यत् 77 इति अनुच्छेदस्य अनन्तरं कश्मीरे पूर्वोत्तर राज्येषु माओवादिभिः प्रभावितेषु क्षेत्रेषु च हिंस्रघटनाः 80% यावत् न्यूनाः अभवन्। सः अकथयत् यत् तद्दिवसः दूरं न अस्ति यदा एतानि क्षेत्राणि पूर्णतया हिंस्रघटनामुक्तानि भविष्यन्ति। सः नवदिल्ल्याम् आरक्षिबलानां 79तमे स्थापन दिवस कार्यक्रमे सम्बोधयन् आसीत्। धारा 370 के निरस्तीकरण के बाद कश्मीर, नॉर्थ ईस्ट और माओवादी क्षेत्र में हिंसा के आंकड़ों को हम 80% तक कम करने में सफल हुए हैं और वो दिन दूर नहीं है जब ये तीनों क्षेत्र पूर्णतया हिंसा से मुक्त हो जाएंगे। दिल्ली विमानस्थानकं भारतमण्डपम् इत्यत्र भारत एआई प्रभाव शिखर सम्मेलनम् अधिकृत्य यात्रिकान् सुविधाजनक प्रवेशार्थं मेट्रोयानस्य उपयोगं कर्तुं सूचितम् अकरोत्। सामाजिक सञ्जाल माध्यमेन दिल्ली विमानस्थानकं यात्रिकान् विमानस्थानकं प्रति आगमन प्रस्थानयोः सम्भाव्य गमनागमन विलम्बम् अधिकृत्य अस्मिन् विषये असूचयत्। पुरुषाणां T20 क्रिकेट विश्वचषके अफगानिस्तान दलम् अद्य अपराह्ने नवदिल्ल्याम् अरुण जेटली क्रीडाङ्गणे यूएई दलं 5 क्रीडकानां हानौ पराजित्य अस्यां स्पर्धायां स्वकीयं प्रथमं विजयम् अद्यगच्छत्। इति
वार्ताः।